मदाय रसः अच्युतः ॐ असे कतामोऽसे तस्मै शुश्रूषा सुमङ्गलं सत्यराजङ्गा श्रेष्ठते लक्ष्मीश्च पत्न्याः बहुराष्ट्रपार्श्वे नक्षत्राणि रूपलाशनोऽप्याक्तम् इस्नानिसाना मम्म ईशाना सर्पलोका महिषाणः ॐ सर्वासुरभ्यो मर्दनं भवते परमो व एषा तन्नोच्चत्परमम् सुरभ्यो मर्दनं भवते गन्धेन एवेन नेतदाभिः सिञ्चन्ते अथासु मंगल नाम नाम मंत्रयते प्रियंकर श्रेयस्कर भूयस्तरोति ब्रह्मा प्रसूतः कल्याणी मानसीं वाच वदानिते अथासि संकुर्वन्तो हिरण्याशतानि कामासु मनस्या मानः तन्ना अवत्नानि सतः दायस्मान्ना जरिष्ये यथाः सहस्रशीर्षात्तरकः सहस्राक्षः सहस्रपाद सभूमिं सर्वता स्तुत्वा यतेष्टदशाङ्गुलं पुरुष वेदं सर्पं भूतं यच्चक्राम् उतं कृतं त्वास्य साहाना जगन्नाः पुरोहितिः एताः बाणस्य माहिमाः पूज्यायां च पुरुषः त्रिपादशमृतं दिवेः त्रिपादुत्थपुरुषः पादोऽस्यः भवत्गुणाः ततो विश्वं जक्राः मत्सासननसने अभिः ततो विराटजायतभिः राजो अधिपुरुषाः सजातः अच्छाहृच्छता पश्चात् भूमिमतो पुरः ॐ तस्मात्त्यक्त्या सर्वभूतः सम्भूतं प्रसादाज्यं पशुंश्चक्रेः वायव्यां नारण्याभ्यम्यश्च ॐ
तस्मात् सर्वभूताः रोचः शावानी चक्किरः चक्के छन्दागुसेः चक्किरः तस्मात् विच्वास्तस्मात् जतायता ॐ तस्मादस्व अजायन्त जेष्वेः चोर्भवः यादताः गावोः चक्कीर तस्मात् उस्माजातः अजाभयः त्वं चक्यां बर्हेसे गच्छन् पुरुषं जातमग्रतः तेन देवाः अचयन्ता सख्याः रोषयश्च जत्पुरुषं ध्यायेत् कतिधर्या कल्पान् मुखं किमस्यासेतः किं बाहो किमुरुपात उच्यते ॐ ब्रह्मणोऽस्य मुखमासेत् बाहोराजन्यकृतः हृदयदस्याः सद्भ्यो यद्वैश्यां पद्भ्यां शत्रो अजायतः चन्द्रमा मनसो जाताः चक्षुः श्रुतयः अजायत श्रोतात् वायोश्च प्राणश्च मुखात् अग्निरजायत दन्तरिक्षाग् सुस्नादः समभरतता पद्भ्यां भूमिर्दिर्सो श्रोता तथा लोकर्गो अकल्पयन्नः हरिः ॐ जतपुरुषेण हविषा देवाः चज्ञा मतन्नताः वसन्तो अस्यास्य जज्यं ग्रीष्मा इद्वाः शरद्दिवेः सप्तास्यासन्ना परिधायास्त्रः सप्तसमीरः कृताः देवाय तज्ञाः तन्वाना अबध्यं पुरुषं पशोम् ॐ जग्नेन जज्ञाः मयजन्तः देवाः स्थाने धर्मन्या प्रतिमन्यसन्नः ते हनाकं महिमानः सचन्द्र यत्र पूर्वे सद्भ्याः सन्ति देवाः ॐ अद्भ्याः संवृतः पृथिव्येः रसच्चा विश्वकर्मणः समवर्ततग्रे तस्यात्वष्टा विधाता द्रुपमेति तन्ना मर्तस्य देवां जजमानमग्रे